नमस्कार। संस्कृत भाषा शिक्षण में आप सबका हार्दिक स्वागत है। पूर्व पाठ में हमने तव्यत प्रत्यांतों के विषय में जानकारी प्राप्त की। इस पाठ में अनियर प्रत्यांतों के विषय में सीखेंगे। नमो नमः। नमो नमः। संस्कृत भाषा शिक्षणे भवतां सर्वेषां हार्दं स्वागतम्। पूर्वतन पाठे वयं तव्यत् प्रत्ययान्त रूपाणि तेषां प्रयोगं च ज्ञातवन्तः। इदानीं तस्य पुनस्मारणं कुर्मः। इदानीम् एकम् अभ्यासं कुर्मः। मया कार्यं कर्तव्यम्। एतत् उदाहरणवाक्यम्। एतानि वाक्यानि अपूर्णानि सन्ति। तेषां पुरतः धातुः निर्दिष्टः अस्ति। भवन्तः तव्यत् प्रत्ययान्त रूपाणि योजयित्वा वाक्यानि पूरयन्तु। अन्तेवासिना वेदमन्त्रः श्रु। अन्तेवासिना वेदमन्त्रः श्रोतव्यः। समीचीनम्। राधाकृष्णेन लेखः लिख। राधाकृष्णेन लेखः लेखितव्यः। उत्तमम्। तेन आत्मदोषः ज्ञा। तेन आत्मदोषः ज्ञातव्यः। धनिना दानं कृ। धनिना दानं कर्तव्यः। धनिना दानं कर्तव्यम्। धनिना दानं कर्तव्यम्। छात्रेण नियमः स्मृ। छात्रेण नियमः स्मर्तव्यः। गुणिना विज्ञानी दृश्। गुणिना विज्ञानी द्रष्टव्यः। बुभुक्षितेन आहारः खाद्। बुभुक्षितेन आहारः खादितव्यः। एतया कविता गा। वदन्तु। एतया कविता गातव्या। बालकृष्णेन पर्वतः गम्। बालकृष्णेन पर्वतः गन्तव्यः। गुरुणा प्रश्नः पृच्छ। गुरुणा प्रश्नः पृष्टव्यः। यात्रिकेण स्यूतः नी। यात्रिकेण स्यूतः नेतव्यः। बहु समीचीनम्। कर्मणि लिङ्गः स्थाने यथा तव्यत् प्रत्ययः भवति तथा अनियर् प्रत्ययः अपि भवति। अनियर् रूपम् एवं भवति। करणीयं, पठनीयं, स्मरणीयम् इत्यादि। इदानीम् अहं कानिचन क्रियापदानि वदामि। भवन्तः तेषाम् अनियर् प्रत्ययान्त रूपाणि वदन्तु। वदति वदनीयम्। समीचीनम्। रचयति रचनीयम्। स्मरति स्मरणीयम्। खादति खादनीयम्। प्रक्षालयति प्रक्षालनीयम्। सूचयति सूचनीयम्। निन्दति निन्दनीयम्। पश्यति दर्शनीयम्। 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 भक्षयति भक्षणीयम्। पीडयति पीडनीयम्। पिबति पानीयम्। क्रीडति। क्रीडनीयम्। बहु समीचीनम्। गमनीयम, पठनीयम, स्मरणीयम आदि अनियर प्रत्यांत के रूप हैं। जिस अर्थ में तव्यत प्रत्यय का प्रयोग होता है उसी अर्थ में अनियर प्रत्यय का भी प्रयोग होता है। अर्थात गंतव्यम, गमनीयम इन दोनों का अर्थ समान है। इदानीं भवन्तः रूपाणि ज्ञातवन्तः। इतः परं वाक्ये प्रयोगं जानीमः।
अत्र सेवकेन करणीयं, बालकेन पठनीयं, महिलया स्मरणीयं, कपिना खादनीयं, अर्चकेन पूजनीयम्। एतादृशवाक्यानि भवन्तः वदन्तु। भवती वदतु। लेखकेन लेखनीयं, सख्या गानीयं, नागेन्द्रेण स्मरणीयं, मया गमनीयम्, अध्यापकेन शिक्षणीयं, सर्वैः ज्ञानीयम्, अस्माभिः क्रीडनीयम्, बालकेन चिन्तनीयम्, गुरुणा पाठनीयं, मात्रा आनीयम्, पिता वदनीयं, पित्रा वदनीयं। समीचीनं वदतु। पित्रा वदनीयं, त्वया वदनीयं, सखीभिः गमनीयम्। अनियर प्रत्यांत के प्रयोग में कर्तृवाचक शब्द में तृतीया विभक्ति होती है। यह आपने उदाहरण सहित देखा है। इदानीं कर्मसहितवाक्यं पश्यामः। अनीयर् प्रत्ययान्त रूपम् अपि कर्मपदस्य लिङ्गम् अनुसरति। पश्यन्तु, पाठः पुल्लिङ्गे अस्ति, पठनीयः पुल्लिङ्गे। पत्रिका स्त्रीलिङ्गे अस्ति, पठनीया स्त्रीलिङ्गे। वाक्यं नपुंसकलिङ्गे अस्ति, पठनीयं नपुंसकलिङ्गे अस्ति। इदानीम् एतानि वाक्यानि भवन्तः पठन्तु। बालकेन पाठः पठनीयः, बालकेन पत्रिका पठनीया, बालकेन वाक्यं पठनीयम्। भवन्तः ज्ञातवन्तः यत् अनीयर् प्रत्ययान्त रूपाणि कर्मपदस्य लिङ्गम् अनुसरन्ति इति। इदानीं वयम् एकम् अभ्यासं कुर्मः। श्वः मया किं किं करणीयम् इति अहं कानिचन वाक्यानि वदामि। अनन्तरं भवन्तः अपि वदन्ति। मया अल्पाहारः स्वीकरणीयः, मया पत्रिका पठनीया। एतेन क्रमेण भवद्भिरपि किं किं करणीयम् इति चिन्तयित्वा वदन्तु। भवती वदतु। मया नृत्यं करणीयम्, मया टिप्पणी लेखनीया, मया शिरस्नानं करणीयम्, मया वाक्या चिन्तनीयम्, मया वाक्यं चिन्तनीयं। पुनः वदतु। मया वाक्यं चिन्तनीयम्, मया जलं पानीयम्, मया समुद्रस्नानं करणीयम्, मया सन्ध्यावन्दनं करणीयम्, मया नूतनवस्त्रं धरणीयम्, मया प्रातः योगासनं करणीयम्, मया देवपूजा करणीया, मया दूरदर्शनं दर्शनीयम्, मया पाठः पठनीयः, मया प्रश्नः लेखनीयः।
अनियर प्रत्यांत रूप कर्म पद के लिंग का अनुसरण करता है। पूर्व उदाहरणों में यह आपने देखा है। यथा अनियर प्रत्ययान्त रूपाणि कर्मपदस्य लिंगम् अनुसरन्ति, तथैव कर्मपदस्य वचनम् अपि अनुसरन्ति। उदाहरणं पश्यामः। अत्र पश्यन्तु, बालकेन पाठः पठनीयः। बालकेन पाठौ पठनीयौ। बालकेन पाठाः पठनीयाः। पठन्तु। बालकेन पाठः पठनीयः। समीचीनम्। बालकेन पाठौ पठनीयौ। बालकेन पाठाः पठनीयाः। इदानीम् एतानि वाक्यानि शृण्वन्तु। कर्मपदं स्त्रीलिङ्गं भवति चेत् वाक्यानि एवं: गोविन्देन वार्ता पठनीया। गोविन्देन वार्ते पठनीये। गोविन्देन वार्ताः पठनीयाः। तथैव कर्मपदं नपुंसकलिङ्गं भवति चेत् वाक्यानि एवं भवन्ति: तरुणेन चित्रं दर्शनीयम्। तरुणेन चित्रे दर्शनीये। तरुणेन चित्राणि दर्शनीयानि। इदानीं वयम् एकम् अभ्यासं कुर्मः। अहं कानिचन वाक्यानि वदामि। एतेषु वाक्येषु कर्मपदम् एकवचनान्तं भवति। भवन्तः बहुवचने परिवर्त्य वाक्यानि पुनः उच्चारयन्ति। तया श्लोकः लेखनीयः। तया श्लोकाः लेखनीयाः। पूजकेन देवः अर्चनीयः। पूजकेन देवाः अर्चनीयाः। सज्जनेन दुर्गुणः त्यजनीयः। सज्जनेन दुर्गुणाः त्यजनीयाः। महिलया शाटिका धरणीया। महिलया शाटिकाः धरणीयाः। बालिकया वाटिका गमनीया। बालिकया वाटिकाः गमनीयाः। नाविकेन नदी तरणीया। नाविकेन नद्यः तरणीयाः। हरिणा लेखनी स्वीकरणीया। हरिणा लेखन्यः स्वीकरणीयाः। रजकेन वस्त्रं प्रक्षालनीयम्। रजकेन वस्त्राणि प्रक्षालनीयानि। स्वामिना कार्यं चिन्तनीयम्। स्वामिना कार्याणि चिन्तनीयानि। धनिकेन रूप्यकं गणनीयम्। धनिकेन रूप्यकाणि गणनीयानि। अनियर प्रत्यांत रूप कर्म पद के वचन का भी अनुसरण करता है। इसका उदाहरण आपने अभी देखा है। वचन परिवर्तन का अभ्यास भी आपने देखा है। एवंच तव्यत् प्रत्ययान्तानाम् अनियर प्रत्ययान्तानां च रूपे भेदः अस्ति। तथापि अर्थस्तु समानः एव। अतः बालकेन पठनीयं, बालकेन पठितव्यम् इति उभयथापि प्रयोगं कर्तुं भवन्तः अर्हन्ति। वयम् इदानीम् एकं सुभाषितं शृण्मः।
निपानमिव मण्डूकाः सरः पूर्णमिवाण्डजाः निपानमिव मण्डूकाः सरः पूर्णमिवाण्डजाः स्वोद्योगं नरमायान्ति स्वोद्योगं नरमायान्ति विवशाः सर्वसम्पदः स्वोद्योगं नरमायान्ति विवशाः सर्वसम्पदः स्वोद्योगं नरमायान्ति विवशाः सर्वसम्पदः विवशाः सर्वसम्पदः विवशाः सर्वसम्पदः निपानमिव मण्डूकाः सरपूर्णमिवाण्डजाः निपानमिव मण्डूकाः सरः पूर्णमिवाण्डजाः स्वोद्योगं नरमायान्ति स्वोद्योगं नरमायान्ति विवशाः सर्वसम्पदः स्वोद्योगं नरमायान्ति विवशाः सर्वसम्पदः स्वोद्योगं नरमायान्ति विवशाः सर्वसम्पदः विवशाः सर्वसम्पदः विवशाः सर्वसम्पदः। अस्मिन् सुभाषिते पुरुषप्रयत्नस्य महत्त्वं वर्णितम् अस्ति। मण्डूकाः स्वयमेव जलस्थानं गच्छन्ति, पक्षिणः स्वयमेव सरोवरं गच्छन्ति, तथैव सर्वाः सम्पत्तयः उद्योगशीलं पुरुषम् उपगच्छन्ति इति। सुभाषित का अर्थ: मेढक स्वयं ही जल स्थान पर जाते हैं, पक्षी भी जल पीने के लिए स्वयं ही सरोवर में जाते हैं। इसी प्रकार सभी प्रकार की संपत्ति उद्यमशील मनुष्य के पास स्वयं ही आ जाती है। तुंगभद्रायाः तीरे कश्चन ग्रामः आसीत्। तत्र मायणः नाम कश्चन गृहस्थः निवसति स्म। तस्य 3 पुत्राः, सायणः, भोगनाथः, माधवः चेति। 3 अपि तेजस्विनः। ग्रामस्य पार्श्वे कश्चन आश्रमः आसीत्। एते सर्वे तत्र विद्याभ्यासं कुर्वन्ति स्म। माधवः क्रीडायां विद्याभ्यासे च अग्रगण्यः।
अतः गुरूणां प्रियतमः आसीत्। एकदा प्रातःकाले सः मित्रैः सह स्नानार्थं नदीं गतवान्। नद्यां तरन्तः आसन्। कुतश्चित् स्त्रियः चीत्कारः श्रुतः। माधवः नदीतः बहिरागतवान्। चीत्कारम् अनुसृत्य धावितवान्। राजमार्गे एका शिबिका गच्छति स्म। शिबिकां परितः यवनसैनिकाः आक्रमणं कर्तुम् उद्युक्ताः आसन्। शिबिकायाम् एका तरुणी आसीत्। सा तं चीत्कारं कुर्वती आसीत्। माधवः चिन्तयति, किं करवाणि इति। तस्य हस्ते किमपि आयुधं नास्ति, निरायुधः। सः तत् अविगणय्य तेषाम् उपरि मुष्टिप्रहारं कृतवान्। स्त्रियं रक्षितवान्, किन्तु यवनसैनिकाः तस्य उपरि प्रत्याक्रमणं कृतवन्तः। किन्तु धीरः माधवः, तस्य समीपे कश्चन सैनिकः आसीत्। तस्य हस्तात् खड्गम् आकृष्टवान्। एतेषाम् उपरि आक्रमणं कृतवान्। द्वित्रान् यवनान् मारितवान्। अन्ये यवनाः पलायनं कृतवन्तः। माधवः भयकम्पितां तां गृहं प्रापितवान्। स्वयम् आश्रमम् आगतवान्। युद्धसमये तस्य शरीरं क्षतविक्षतम् आसीत्। तदा गुरुः पृष्टवान्, किं सञ्जातम् इति। माधवः सर्वं निवेदितवान्। तत्र तस्य सहाध्यायिनः पृष्टवन्तः, ब्राह्मणः युद्धं कर्तुम् अर्हति किम्? एतत् धर्मविरुद्धं किल इति। तदा गुरुः वदति, न, एषः श्रेष्ठं धर्मम् आचरितवान्। पूजार्हाणां रक्षणं तेन कृतम् इति। एष एव बालकः अग्रे विद्यारण्य इति प्रसिद्धः। सः एव विजयनगर साम्राज्यं स्थापितवान्। कथायाः अर्थः अवगतः खलु? आम्, अवगतः। धन्यवादः। नमो नमः। नमो नमः। इसी के साथ ये पाठ यहीं समाप्त होता है। अगले पाठ में फिर मिलेंगे इसी वादे